ओम मनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितप्रकरणस्यापि अपत्याधिकारः इत्यवान्तरप्रकरणे अस्माकं पाठः प्रचलति। गतपाठः अस्माकं क्रमे गतपाठः तत्र चतुस्त्रिंशः पाठः प्रवृत्तः। तस्मिन् चतुस्त्रिंशे पाठे अस्माभिः सर्वादौ तावत् सूत्रं पठितं कुलात् खः इति। तत्र कुलशब्दात् अपत्यार्थे ख इति प्रत्ययः भवति, कुलीनः इति रूपं साधितं। ततश्च अस्माभिः तत्र सूत्रं पठितम् अपूर्वपदादन्यतरस्याण्यड्ढकयोम् इति। तत्र कुलात् एव अपूर्वपदात् कुल इत्यस्मात् शब्दात् विकल्पेन यत् प्रत्ययः ढकञ् इति च प्रत्ययः पक्षे ख इति प्रत्ययोऽपि भवति इति पठितम्। क्रमशः तत्र कुल्यः, कौलेयकः, कुलीनः इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। तदनन्तरं सूत्रं पठितं महाकुलादैङ्खयम् इति। महाकुलशब्दात् ऐं प्रत्ययः खञ् प्रत्ययः च भवति, अन्यतरस्याम् इत्यनुवर्तते, अतः पक्षे ख इति प्रत्ययोऽपि भवति। माहाकुलः, माहाकुलीनः, महाकुलीनः इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। तदनन्तरं सूत्रं पठितं दुष्कुलाढ्ढक् इति। तत्र दुष्कुल इत्यस्मात् शब्दात् ढक इति प्रत्ययः पक्षे ख प्रत्ययः अपि भवति इति अर्थः अस्य सूत्रस्य दृष्टः। दौष्कुलेयः इति उदाहरणं पक्षे दुष्कुलीनः इत्यपि उदाहरणम् अस्माभिः साधितम्। तदनन्तरं स्वसृच्छः इति सूत्रं पठितं। तत्र स्वसृ इत्यस्मात् शब्दात् छ प्रत्यये परतः स्वश्रीयः इति उदाहरणम् अस्माभिः साधितं। समीचीनं। ततः सूत्रं पठितं भ्रातुर्व्यच्च इति। भ्रातृ इत्यस्मात् शब्दात् व्यत् इति प्रत्ययः पठितः। चात् छ प्रत्ययोऽपि भवति, भ्रातृव्यः भ्रात्रीयः इति उदाहरणद्वयं सिद्धं भवति। तदनन्तरं सूत्रं पठितम् अस्माभिः व्यंसपत्ने इति। भ्रातुः नाम भ्रातृ इति शब्दात् अपत्यार्थे तत्र व्यन् इति प्रत्ययः भवति। प्रकृतिप्रत्ययसमुदायेन शत्रौ वाच्ये शत्रोः अर्थः शत्वर्थः यदि तत्र प्रकृतिप्रत्ययसमुदायेन अवगम्यमानः भवति तर्हि तत्र भ्रातृव्यः शत्रुः इति भ्रातृव्यः इति उदाहरणं साधितं। स्वरे विशेषः भवति नित्करणसामर्थ्यात् प्रत्ययस्य। ततः लक्षणया पाप्मना भ्रातृव्येण इति सूत्रं तत्र इति प्रयोगः तत्र लक्षणया साधितं। यतः भ्रातुः पुत्रः पाप्मा तु न भवितुम् अर्हति, नाम पापं न भवितुम् अर्हति, परन्तु पाप्मा इति विशेषणेन हिंसकादित्वं तस्मिन् आरोप्यते लक्षणया इति कृत्वा लक्षणया सोऽयं प्रयोगः अपि अस्माभिः साधितः। ततः अनन्तरं रेवत्यादिभ्यष्ठक् इति सूत्रस्य पदच्छेदः, अस्य विभागः। अस्मिन् गणे च रेवती, अश्वपाली, मणिपाली, द्वारपाली, वृकवञ्चिन्, वृकबन्धो, वृकग्राह, कर्णग्राह, दण्डग्राह,
कुञ्जु तत्र कुक्कुटाक्ष, ककुदाक्ष, चामरग्राह इत्यादीनि शब्दस्वरूपाणि अपि एतद् गणस्थाने अस्माभिः पठितानि इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। इदानीं वयं तत्र अग्रिमस्य पाठस्य आरम्भं कुर्मः। गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः हिंसकत्वगुणयोगात् लाक्षणिकः इत्यर्थः। ततः रेवत्यादिभ्यष्ठक् इति व्याख्यायाम् एतावत् अस्माभिः पठितम्। अद्य तावत् अस्य प्रकरणस्य अपत्याधिकारप्रकरणस्य 35 पाठः आरब्धः भवति। 35 पाठे अस्मिन् तदेव रेवत्यादिभ्यष्ठक् इति सूत्रस्थः विचारः अस्माभिः करिष्यते। तत्र कथयति व्याख्याता अपत्ये इति शेषः नाम रेवत्यादिगणे पठितेभ्यः शब्देभ्यः अपत्यार्थे ठक् इति प्रत्ययः भवति इति कथयति अग्रे। ढगाद्यपवादः इति, यतः तत्र केचन शब्दाः रेवत्यादिगणे स्त्रीलिङ्गे पठिताः। रेवती, अश्वपाली, मणिपाली, द्वारपाली एवं खलु। अतः तेभ्यः स्त्रीभ्यो ढक् इत्यनेन अपत्यार्थे ढक् प्रत्ययः प्राप्तः। अन्येभ्यः तु अकारान्तेभ्यः इञ, हलन्तेभ्यश्च अण इति प्राप्तः। अतः तेषां सर्वेषामपि अपवादः अयं ठक् भवति इति। समीचीनं। कथयति अङ्गस्य इति अधिकृतं पञ्चम्या विपरिणम्यते इति कथयति। परन्तु अत्र रेवत्यादिभ्यष्ठक् इत्यस्मिन् सूत्रे अङ्गस्य इति अधिकारः कुतः आपतितः इति मया तु न ज्ञायते। यतः ततः पूर्वं विंसपत्ने भ्रातुर्व्यच्च स्वसृष्ठः दुष्कुलाढ्ढक् महाकुलादैखयों अपूर्वतादन्यतरस्यान्यट्ठकयों कुलात्खः इत्यादीनि सूत्राणि सन्ति। तेषु च सूत्रेषु अङ्गाधिकारः न भवति खलु। तर्हि आम्, अस्तु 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 ममेव दोषः, ममेव प्रमादः। अङ्गस्य इति अधिकृतं तु अग्रिमस्य सूत्रस्य विवरणम् आरब्धवान् एषः। रेवत्यादिभ्यष्ठक् इत्यत्र तु यावदस्ति तावदुक्तवान्। किं ढगाद्यपवादः नाम अपत्ये ठक् प्रत्ययः भवति। आम् सत्यम्। अग्रिमं यत् सूत्रं वर्तते, किं यत् पठनीयम् अस्माभिः ठस्येकः इति, तद् अङ्गाधिकारे पठ्यते। अतः तद्विषये इतः अग्रे वक्ष्यते। भवतु नाम सम्यगेव भवतु। तर्हि इदानीम् अस्माभिः पुनः सप्तमाध्यायं प्रति गन्तव्यं वर्तते। कुतः? यतः ठ स्थाने कश्चन विशेषः सप्तमाध्याये उक्तः वर्तते। सः विशेषः अत्र अस्माभिः पठनीयः आदौ। तदनन्तरं रेवत्यादिभ्यष्ठक् इत्यस्य सूत्रस्य उदाहरणानां सिद्धिर्भविष्यति। अतः अग्रिमं सूत्रम् उच्यते किं ठस्येकः इति। समीचीनम्। अतः तत्र पश्यन्तु, सप्तमाध्यायः भवति। तत्र सप्तमाध्यायस्य तृतीयः पादः भवति। तृतीयपादे अपि 50 इदं सूत्रं भवति ठस्येकः इति।
अङ्गस्य इति अनुवर्तते। एवं खलु षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं किम्? अङ्गस्य इति। ततः कथयति व्याख्याता, अङ्गस्य इति अधिकृतं पञ्चम्या विपरिणम्यते, नाम पञ्चम्यन्ततया विपरिणामं स्वीकृत्य आगच्छति तद् इति। तदाह अङ्गात् परस्य ठस्य इति। तत्र सूत्रे द्वे एव पदे स्तः। ठस्य इति एकं षष्ठीविभक्तेः एकवचनान्तम्, इकः इति अपरं प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। अतः अङ्गस्य अधिकारे इदं सूत्रं पठितं भवति इति कृत्वा तस्य अत्र अनुवर्तनं भवत्येव। तच्च षष्ठ्यन्ततया विपरिणम्यते। अतः तत्र अङ्गात् परस्य, अङ्गात् इत्यत्र पञ्चमी, षष्ठ्यन्ततया न पञ्चम्यन्ततया विपरिणम्यते। अङ्गात् इत्यत्र पञ्चमी विपरिणामेन तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थित्या तत्र आदेः परस्य इत्यपि विहितं भवति। परस्य ठस्य नाम अङ्गात्, नाम अङ्गञ्च किं? यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति। अतः ततः परः यः ठक् तस्य अथवा ठ यः वर्तते तस्मिन् यः ठ इति व्यञ्जनरूपः भागः तस्य स्थाने इक इति आदेशः भवति। एवं खलु? व्याख्याता कथयति, ठकारस्य इत्यर्थः नाम ठ इत्यस्मिन् अपि यः व्यञ्जनरूपः ठ इति भागः तस्य स्थाने तत्र इक इति आदेशः भवति। सम्यक्। तत्र उदाहरणं साधनीयम् अस्ति अस्माभिः। रैवतिकः इति। अस्य उदाहरणस्य विग्रहः कर्तव्यः। रेवत्याः अपत्यं पुमान् इति। रैवतिकः इति। तत्र रेवती ङस् इत्यस्मात् ठक् प्रत्ययः केन? रेवत्यादिभ्यः ठक् इत्यनेन। ठक् कित् अस्ति, अतः कित्वात् किति च इत्यनेन आदिवृद्धिः भवति। आद्यः वर्णः ए इति अस्ति, रेफोत्तरवर्ती, तस्य स्थाने ऐ इति आदेशः भवति। अतः रैवती इक, नाम ठ स्थाने इक् इति आगतम्, इक इति। ततः रैवती इक इत्यवस्थायां रैवती इत्यत्र तकारात् परतः यः ईकारः तस्य यस्य इति च इत्यनेन लोपः भवति। अतः रैवत् इक रैवतिका इति सिद्ध्यति। ततः सुप्रत्ययः भवति सस्यऋत्वे विसर्गे सति रैवतिकः इति रूपं सिद्धं भवति। सम्यक्। ततः अग्रे कथयति व्याख्याता, रैवतिक इति रेवत्याः अपत्यम् इति विग्रह इति सर्वम् अस्माभिः कृतम्। अग्रे कथयति, ठकिककारः इत्। ठक् प्रत्यये ककारस्य इत् संज्ञा अस्ति, अतः एव किति च इति प्रवर्तते खलु इत्युक्तमेव। अग्रे कथयति, अकारः उच्चारणार्थः इति। यश्च तत्र अकारः वर्तते, ठकारात् परतः यः अकारः वर्तते सः उच्चारणार्थः अस्ति। अर्थात् तत्र ठक् इत्यस्मिन् प्रत्यये केवलः व्यञ्जनरूपः वर्णः एव वर्तते ठ इति। कथयति, ठकारस्य इकः अदन्तः आदेशः
तस्य ठ इति व्यञ्जनस्य स्थाने यः इक इति आदेशः भवति सः तु अदन्तः, सः अकारान्तः अस्ति। तस्य अकारस्य इति संज्ञा तु अत्र न भवति, सः अकारान्तः एव वर्तते। तस्य नाम इति क्षन्तव्यः, इति संज्ञा न, सः अकारः उच्चारणार्थकः नास्ति। इकादेशे विद्यते यः अकारः सः उच्चारणार्थकः नास्ति, सः तत्र वस्तुतः अस्ति। अत एव रैवतिक इत्यत्र अन्ते अकारः श्रूयते। यदि ठ अपि व्यञ्जनरूपं तस्य स्थाने विहितः यः आदेशः सः अपि ककारान्तः इक् इति, तर्हि तु रैवतिक् इति प्रातिपदिकम् अनिष्टं लब्धं स्यात्। ततः च सुप्रत्यये सति हल्ङ्यादिना तस्य लोपे सति रैवतिक् इति अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु अपेक्षितः रैवतिकः, स च रैवतिक इत्यस्य शब्दस्य अकारान्तत्वादेव सिद्ध्यति इति। ततः तत्र उच्यते, व्याख्यात्र उच्यते अङ्गात् किम् इत्युच्यते। नाम अङ्गस्य इति अधिकारे खलु इदं पठितं, तर्हि अङ्गात् इति किमर्थं स्वीक्रियते इति कथयति। कर्मठः इत्यत्र ठकारस्य न भवति, नाम अङ्गात् विहितस्य ठकारस्य एव तत्र इकादेशः भवति। यः अङ्गात् न विहितः साक्षात् ठकारः तस्य तु इकादेशः न भवति। यदि अङ्गात् इति नोच्येत तर्हि कर्मठ इत्यत्र प्रयोगे अपि यः प्रत्ययस्थः ठकारः श्रूयते तस्य ठकारस्य स्थाने अपि इकादेशः स्यात्। इदानीं तदर्थं सकृत् कर्मठ इत्यस्य शब्दस्य रूपसिद्धिः अस्माभिः अत्र प्रत्युदाहरणस्य अवगमनदृष्ट्या सामान्यतया ज्ञातव्या भवति। तत्र कर्मणि घटोत्थच् इत्यनेन सूत्रेण कर्मन् शब्दात् कर्मणि घटते इत्यस्मिन् अर्थे कर्मन् इत्यस्मादेव शब्दात् अठच् प्रत्ययः विधीयते। कः प्रत्ययः? अठच् इति प्रत्ययः। अठच् इति प्रत्ययः चित् अस्ति, अर्थात् तस्य चकारस्य इत् संज्ञा भवति, अठ इति अवशिष्यते। समीचीनम्। अतः तत्र कर्मन् अठ इत्यवस्थायां तत्र यः कर्मन् इति शब्दः अस्ति किल, तस्य टेः लोपः भवति नस्तद्धिते इत्यनेन। नान्तस्य पदस्य टेर्लोपः स्यात् तद्धिते परतः। समीचीनम्। अतः कर्म अठ कर्मठ सुप्रत्ययः सस्यरुत्तविसर्गे सति कर्मठः इति सिद्ध्यति। सम्यक्। तर्हि तत्र कथयति अग्रे, एतावता रूपसिद्धिः ज्ञाता। अधुना अत्र प्रत्युदाहरणविचारं प्रविशन्तु। तत्र उच्यमानमस्ति अङ्गात् किम्, नाम अङ्गात् यदि नोच्येत तर्हि कथयति कर्मठ इत्यत्र ठकारस्य न भवति इति। नाम प्रकृते अङ्गात् ठकारः न विहितः वर्तते, ठ प्रत्ययः न विहितः वर्तते। यथा रेवती इत्यस्मात्
ठक् इति विहितः रेवती इति अङ्गात् तद्वत् प्रकृते कर्मन् इति अङ्गात् ठ इति न विहितः वर्तते, अपि तु अठ इति विहितः वर्तते, अर्थात् अठच् इति प्रत्ययः विहितः वर्तते। समीचीनम् इति एकं कारणं यत् अत्र ठ इत्यस्य स्थाने इकादेशः न भवति इति। सम्यक् अग्रे पश्यन्तु। अत्र भाष्ये अङ्गसम्बन्धिठस्य इति व्याख्याने नाम तत्र अङ्गात् इति व्याख्यानं न कृत्वा अङ्गस्य इत्यत्र षष्ठी अस्ति, अतः षष्ठ्याः तत्र अङ्गसम्बन्धी तत्र सम्बन्धषष्ठीमादाय अङ्गसम्बन्धिठस्य इति व्याख्याने कर्मठ इत्यत्र सुपं प्रति कर्मठ शब्दस्य आङ्गत्वात् तदीयठस्य इकादेशम् आशङ्क्य अङ्गसंज्ञानिमित्तं यः ठकारः तस्य इकः भवति। तादृशश्च ठकारः प्रत्ययः एव भवति, न च ठकारः न च इह ठकारः प्रत्ययः इति समाहितम् इति कश्चन विशिष्टः तत्र विचारः उक्तः वर्तते। एतां व्याख्यातुः अस्य विवरणस्य आदौ अहं भावं कथयामि। व्याख्यायां किमुक्तं? व्याख्यायां भाष्यस्य मतमादाय अङ्गस्य इति अङ्गात् इति पदस्य पदकृत्यं नाम चारितार्थ्यमत्र उक्तं वर्तते, पदस्य चारितार्थ्यमत्र प्रतिपादितं वर्तते। तत् कथमिति चेत् भाष्ये अस्य अर्थः अङ्गात् परस्य इति न कृतः, तत्र प्रकारान्तरेणापि व्याख्यानं कृतं वर्तते इत्यपि, परन्तु प्रकारान्तरेणापि कृतं वर्तते व्याख्यानं। प्रकारान्तरेण व्याख्याने किमुक्तम्? अङ्गसम्बन्धिठस्य एवम् उक्तं, नाम अङ्गेन सम्बन्धः वर्तते यस्य ठस्य। तर्हि पश्यन्तु, इति व्याख्याने कर्मठ इत्यत्र सुपं प्रति कर्मठशब्दस्य अङ्गत्वात् नाम सुपं प्रति नाम कर्मन् इति तत्र सुबन्तं वर्तते, यतः सुबन्तादेव खलु तद्धित प्रत्ययः भवति, अयम् अठच्चपि सुबन्तमेव वर्तते, अतः सुपं प्रति अर्थात् सुबन्तं कर्मन् इति शब्दं प्रति कर्मठशब्दस्य अङ्गत्वात् नाम तत्र कर्मठशब्दः यः वर्तते तस्य आङ्गत्वं वर्तते, समग्रस्यापि शब्दस्य आङ्गत्वं वर्तते। एवं खलु? कुतः? यतः कर्मन् इत्यस्मात् शब्दात् यः अठच् विहितः सः अठच् अङ्गसम्बन्धी वर्तते, नाम अङ्गेन सह तस्य सम्बन्धः वर्तते। कुतः? अङ्गसम्बन्धिनः ठस्य इति व्याख्याने सति सः ठ प्रत्ययरूपः भवतु न भवतु वा, परन्तु प्रत्ययः तत्र अठच् इत्येव अङ्गीकुर्मः, परन्तु तस्मिन् अठचि अपि ठकारः अस्ति खलु, अतः तस्य ठकारस्य कथञ्चित् अङ्गेन सह सम्बन्धः अस्ति एव खलु। समग्रस्य अठच् इति प्रत्ययस्य तु सम्बन्धः अस्ति एव, परन्तु अठचि यः ठकारः तस्यापि सम्बन्धः अस्ति एव खलु। अतः कर्मठशब्दस्य आङ्गत्वात् किं कथयति? तदीयठस्य नाम तस्य अङ्गसम्बन्धिनः यः अङ्गसम्बन्धी यः अठच् इति प्रत्ययः वर्तते तस्य ठस्य तस्य ठकारस्य इकादेशः स्यात् इति भाष्ये आशङ्क्यते। एवं खलु? तर्हि तत्र उच्यते
आशङ्क्य अङ्गसंज्ञानिमित्तं यः ठकारः, नाम अङ्गसंज्ञानिमित्तं यः ठकारः तस्य इकादेशः भवति। एवं खलु। तादृशश्च अङ्गसंज्ञानिमित्तकः ठकारः कः वर्तते? ठक् इति प्रत्ययः एव, यः ठ अवशिष्यते। अठचि विद्यमानः यः ठकारः सः तु अङ्गसंज्ञानिमित्तः नास्ति। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गं। यथा अत्र मूलप्रकृतिः या वर्तते का? तत्र कर्मन्, तस्मात् अठच् न विहितः, तस्मात् ठजेव विहितः, तस्मात् ठ न विहितः वर्तते, तस्मात् अठजेव विहितः वर्तते इति स्मर्तव्यं। ज्ञायते किल? अतः अत्र यः ठकारः, अठचः यः ठकारः वर्तते, तट्ठकारबलात् कर्मन् इति अङ्गसंज्ञां न प्राप्नोति, अपि तु अठच् इति प्रत्ययकारणात् कर्मन् इति अङ्गसंज्ञां प्राप्नोति। आम्, यत्र तु केवलः एषः ठकारः अङ्गसंज्ञार्थं निमित्तं भवति, सः अङ्गसंज्ञासम्बन्धी भवतु वा न वा चिन्ता नास्ति। अङ्गसंज्ञासम्बन्धी अपि भवतु वा चिन्ता नास्ति, परन्तु अङ्गत्वं प्रतिपादयितुं यत्र केवलः एषः ठ इति प्रत्ययः निमित्तं भवति तत्र एव तत्र ठकारस्य स्थाने इकादेशः भवतु। यत्र तु एषः ठ प्रत्ययः अङ्गसंज्ञार्थं निमित्तं न भवति, कारणं न भवति, तत्र तु अस्य ठकारस्य स्थाने इकादेशः न भवति। यथा रेवती इत्यस्य अङ्गत्वं सम्पादनाय ठक् इति प्रत्ययः कारणं भवति, यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति न्यायेन। कर्मन् इत्यस्य अङ्गसंज्ञायाः सम्पादनाय अठच् प्रत्यये विद्यमानः ठकारः कारणं न भवति, अपि तु समग्रः अठच् प्रत्ययः एव कारणं भवति इति तत्र नाम तत्र कथयति अग्रे पश्यन्तु। अङ्गसंज्ञानिमित्तं यः ठकारः तस्य इकः भवति, तादृशः ठकारः प्रत्ययः एव भवति, न च इह ठकारः प्रत्ययः इति समाहितम्। अतः अत्र ठकारः प्रत्ययः नास्ति। क्व? कर्मठः इत्यत्र। कर्मठः इत्यत्र तु अठच् इति प्रत्ययः अस्ति, ठ प्रत्ययः नास्ति इति। अतः तत्र अङ्गसंज्ञार्थं निमित्तीभूतः नास्ति यः ठकारः अठचः मध्ये विद्यमानः यः ठकारः, तादृशस्य स्थाने अपि ठगादेशः इकादेशः न भवतु इति एतदर्थं तत्र उच्यते अङ्गात् परस्य ठस्य इकादेशः स्यात्। सद्यः यदि व्याख्याने विद्यमानस्य भवद्भिः भाष्यस्थः विचारः, यः प्रकारान्तरेण तत्र व्याख्यानं कृत्वा पक्षान्तरे प्रतिपादितः वर्तते यः विचारः, सः विचारः यदि पूर्णतया नापि गृहीतः अभूत्, तर्हि अस्माभिः न्यूनातिन्यूनं एतावान् विषयः तु अवगन्तव्यः यत्र अङ्गात् साक्षात् ठप् प्रत्ययः विहितः भवति तस्य स्थाने एव इकादेशः। समीचीनं। यत्र तु साक्षात् ठप् प्रत्ययः न विहितः भवति, सः क्वचित् कस्यचित् प्रत्ययस्य मध्ये गत्वा स्थितः भवति। कः? ठकारः। तत्र तु तस्य इकादेशः न भवति, यथा कर्मन् इत्यस्मात् अठच् विहितः। अतः तस्य अङ्गात् अत्र अठच् विहितः, अङ्गात् अत्र ठक् न विहितः। अतः कारणादेव अठचि विद्यमानस्य ठकारस्य इकादेशः न भवति, परन्तु ठ
ठकः यः ठकारः तस्य तु इकादेशः भवत्येव इति अस्माभिः तत्र स्पष्टीकरणं बुद्धौ कर्तव्यम्। समीचीनम् इति कश्चन विचारः अत्र उक्तः। अग्रे कथयति, ततश्च ठकी अकारः उच्चारणार्थः। ठकारः एव प्रत्ययः इति विज्ञायते। नाम भाष्यस्य एतादृशसिद्धान्तं वीक्ष्य वयं तत्र एवं वक्तुं शक्नुमः यत् यत्र यत्र अष्टाध्याय्यां तत्र ठक् वा ठञ् वा इत्यादयः विहिताः वर्तन्ते तत्र सर्वत्रापि तस्य ठकः वा ठञः वा यः अकारः वर्तते सः उच्चारणार्थः वर्तते। वस्तुतः तु प्रत्ययस्य तत्र विनिर्मुक्तं स्वरूपं तु ठ इति व्यञ्जनमात्रं भवति इति। अतः ठकारः एव प्रत्ययः इति विज्ञायते तत्र। नाम ठकारः एव तत्र प्रत्ययत्वेन उपतिष्ठते इति। तस्य एव अदन्तः इकादेशः भवति इति एकः पक्षः। अपरत्र कथयति, ठस्येति सङ्घातग्रहणम् इत्यभिभाष्ये स्थितं। भाष्ये एवमपि स्थितं वर्तते यत् ठस्य इत्यत्र ठकार अकारयोः सङ्घातस्य एव ग्रहणं कर्तव्यं। सङ्घातो नाम समूहः। नाम ठ इत्यस्य केवलं व्यञ्जनं न ग्राह्यं, तत्र अकारसहितः ठकार अकारयोः तत्र सङ्घातः समूहः ठकि ठञ् वा अस्माभिः ग्राह्यः। तथा यदि तर्हि कथयति अग्रे, यदि एवं पक्षः भाष्यस्य स्वीकर्तव्यः तर्हि कथयति, अस्मिन् पक्षे ठकि अकारः उच्चारणार्थः न भवति। समीचीनं। सङ्घातः एव प्रत्ययः। नाम ठकारः अकारः अनयोः द्वयोः मेलनेन प्रत्ययः ठ इति अकारसहितः प्रत्ययः अवगन्तव्यः। अग्रे कथयति, इकादेशे अकारः उच्चारणार्थः एव इत्यलं। यदि अयं पक्षः स्वीकर्तव्यः तर्हि तु यः आदेशः क्रियते, कः इकादेशः, कस्य स्थाने, ठकारस्य स्थाने, सः इकादेशः तु तर्हि अदन्तः नाङ्गीकर्तव्यः। तर्हि सः तत्र ककारान्तः एव स्वीकर्तव्यः। यतः ककारान्तः सः इकादेशः यदि स्वीकृतः तर्हि ठकारोत्तरवर्तीयः अकारः सः तु लब्धः भविष्यत्येव। अतः तत्र नाम इकादेशे सति इक् अ, नाम एषः अ ठकारोत्तरवर्ती अ इत्येव अत्र गृहीष्यते। इकादेशः यः सः तु ककारान्तः भविष्यति। इगादेशः तर्हि इति वक्तव्यं स्यात् इति। यदि च भाष्ये प्रथमः पक्षः यः प्रतिपादितः, नाम अत्र ठकारे अकारः उच्चारणार्थः, तर्हि यः आदेशः सः अकारान्तः स्वीकर्तव्यः। अतः पक्षद्वये अपि तत्र एकस्य अभावः अस्माभिः वक्तव्यः, एकस्य च वृद्धिः वक्तव्या। वृद्धिः नाम वर्धनं। नाम यदि ठ इति प्रत्यये अकारः उच्चारणार्थः स्वीकर्तव्यः तर्हि इकादेशः अदन्तः ग्राह्यः। यदि ठकारे अकारः उच्चारणार्थः न, परन्तु ठकाराकारयोः सङ्घातः तत्र ग्राह्यः इति यदि अस्ति तर्हि तु तत्र आदेशे अदन्तत्वं नैव ग्राह्यं। तर्हि आदेशः ककारान्तः एव भविष्यति इति तत्र इति अलं। नाम अस्मिन् सूत्रे एतावता विचारेण अलम् इति कथयति व्याख्याता। एवञ्च रैवतिकः इति रूपं साधितं। गणस्थान् अन्यान् शब्दान् दृष्ट्वा भवन्तः अन्येषामपि रूपाणां तत्र सिद्धिं कर्तुं शक्नुवन्ति। यथा तत्र अन्ये शब्दाः यथा पठिताः वर्तन्ते। एकम् उदाहरणम् इतोपि वदामि। अश्वपाली
तर्हि आश्वपालिकः, अश्वपाल्याः अपत्यम् आश्वपालिकः। मणिपाली माणिपालिकः, द्वारपाली द्वारपालिकः। वृकवञ्चिन् वार्कवञ्चिकः, वृकबन्धु वार्कबन्धिकः। तत्र उकारस्य यण भविष्यति, एवं खलु इति एव चिन्तयामि। वृकग्राहः, वार्कग्राहिकः, कर्णग्राहः, कारणग्राहिकः, एवं रीत्या अन्यानि सर्वाणि उदाहरणानि अस्माभिः रेवत्यादिगणे पठितेभ्यः शब्देभ्यः ठकप्रत्ययस्य विधानेन इकादेशस्य च विधानेन साधयितुं शक्यन्ते। समीचीनम्। एवञ्च ठस्येकः इति सूत्रस्थः विचारः समाप्तिं गतः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवम्। इदानीं पुनः चतुर्थाध्यायं प्रति आगच्छन्नस्ति ग्रन्थकारः, अतः पुनः तत्र अस्माभिः अष्टाध्याय्यामपि चतुर्थाध्यायोन्मुखैः भाव्यम्। सूत्रं भवति गोस्त्रियोः कुत्सनेन च इति। तत्र गोस्त्रियोः इति नास्ति, गोस्त्रियाः कुत्सनेन च, मया एव अशुद्धम् उच्चारितम्। नैव मया पुनरपि अशुद्धमेव उच्चार्यमाणमस्ति, पुनः उच्चारयामि, क्षन्तव्यः। गोत्रस्त्रियाः कुत्सनेन च इत्यस्ति सूत्रम्। गोस्त्रियोरुपसर्जनस्य इति सूत्रस्य कश्चन संस्कारः बुद्धौ आसीत्, अतः वस्तुतः सूत्रं किमस्ति, गोत्रस्त्रियाः कुत्सनेन च, एवं रीत्या वर्तते इदं सूत्रं। समीचीनं। सूत्रस्य पदच्छेदः द्रष्टव्यः। गोत्रस्त्रियाः पञ्चमी विभक्तेः एकवचनं भवति। कुत्सने इति सप्तमी विभक्तेः एकवचनान्तं भवति। ण इति लुप्तप्रथमान्तनिर्देशः भवति। च इति अव्ययपदं भवति। नाम ण इत्यत्र प्रथमा विभक्तिः वर्तते, परन्तु सुपां सुलुक् इत्यादिना सूत्रेण तस्य लुक् भवति इत्यर्थः। ततः च इति अव्ययम् अस्ति एव इति उक्तमेव। इदानीं तत्र विग्रहं पश्यामः। गोत्रस्त्रियाः इत्यत्र पञ्चमी विभक्तेः एकवचनं खलु उक्तम्, अतः तत्र गोत्रञ्च सा स्त्री च, गोत्रस्त्री इति कर्मधारयः अत्र आश्रयणीयः। कर्मधारयसमासः, कर्मधारय तत्पुरुषसमासः वक्तव्यः। सम्यक्। रेवत्यादिभ्यष्ठक् इत्यस्मात् ठक् इत्यनुवर्तते। तस्यापत्यं समर्थानां प्रथमाद्वा तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि अत्र अनुवर्तते। समीचीनं भवतु। ततः तत्र अग्रे कथयति। व्याख्याता किं कथयति तत् पश्यामः। ण इति लुप्तप्रथमाकम् उक्तमेव, चात् ठगनुगृह्यते, नाम ठकः अनुवर्तनमत्र भवति इत्यपि उक्तमेव। तदाह गोत्रञ्चया स्त्री इत्यादिना सामर्थ्यादिति। गोत्रञ्चया स्त्री नाम सूत्रार्थं कथम् उक्तवान् तद् आदौ वयं पश्यामः। मूले किं कथयति पश्यन्तु। गोत्रं या स्त्री, एवं खलु, गोत्रापत्यानि भवन्ति किल, तानि अत्र गृह्यन्ते। अपत्याधिकारः एषः, अतः अपत्यं पौत्रप्रभृतिगोत्रम् इति शास्त्रीयमेव गोत्रमत्र गृहीष्यते। अपत्याधिकारात् बहिः तु द्वितीयाध्याये वा अन्यत्र वा तत्र तु गोत्रं लौकिकमेव गृह्यते इत्यपि बुद्धौ स्थापनीयम्। तर्हि किं कथयति। गोत्रं या स्त्री, नाम गोत्रापत्यं यदि स्त्री काचित् वर्तते, स्त्रीलिङ्गे यदि वर्तते, तद्वाचकात् शब्दात् णठकौ स्तः
कुत्सायां नाम कुत्सितं गोत्रापत्यं तत् स्यात् इति। कुत्सायां गम्यमानायां, कुत्सा नाम निन्दा, गरः वा, एवं खलु। तत्र कुत्सने इत्युक्तं खलु सूत्रे, तस्मात् अयमर्थः लभ्यते। कुत्सायां, कुत्सने इति ल्युडन्तं, कुत्सा इति अङन्तं स्त्रीलिङ्गे टाबन्तं च, अतः अयं सूत्रार्थो भवति। अतः कुत्सायां प्रत्ययद्वयं, किं णप्रत्ययः ठक् प्रत्ययश्च गोत्रापत्यं यदि विवक्षितं स्त्रीलिङ्गे भवति तर्हि सम्यक्। आम्, अग्रे कथयति, व्याख्याता किं कथयति, सामर्थ्यादिति। पश्यन्तु, मूले उक्तं तत्र सामर्थ्यात् यूनि इत्युक्तं। पश्यन्तु, नाम अयं नाम एतेन सूत्रेण यौ प्रत्ययौ विधीयमानौ स्तः। कौ ण इति प्रत्ययः अपि च ठक् इति प्रत्ययः, तौ एतत् सूत्रारम्भसामर्थ्यात् अथवा सूत्रस्थविधानारम्भसामर्थ्यात् यून्यपत्ये एव भवतः, नाम एतौ उभौ अपि प्रत्ययौ यून्यपत्यार्थे एव भवतः इत्युच्यते। तत्र कुतः इदमुच्यते, तत्र पश्यन्तु, व्याख्याता किं कथयति, एको गोत्रे इति नियमादिति भावः। नाम गोत्रे अपत्यार्थकः एक एव प्रत्ययः भवति। गोत्रञ्च किम्, अपत्यं, पौत्रप्रभृतिगोत्रं, पौत्रादारभ्य अग्रे अग्रे तेषां सन्ततयः गोत्रसंज्ञकाः भवन्ति इति खलु। तर्हि सूत्रार्थम् अवधानेन पश्यन्तु, गोत्रं या स्त्री तद्वाचकात् शब्दात् णठकौ स्तः, एवं खलु। नाम गोत्रप्रत्ययान्तं यच्छब्दस्वरूपं स्त्रीलिङ्गे विद्यमानं तस्मात् प्रत्ययः भवति इति। तर्हि तस्मात् यः प्रत्ययः भवति सः कस्मिन् अर्थे, सः गोत्रार्थे तु भवितुं नार्हति, एवं खलु। कुतः, यतः गोत्रे तु एक एव प्रत्ययः भवति इति अस्माभिः पूर्वं पठितम् अस्ति। एको गोत्रे इति नियमात्, अवगच्छन्ति खलु। अतः प्रकृते गोत्रसंज्ञकादेव प्रत्ययविधानम् अनर्थकं स्यात्। नाम एकः एव प्रत्ययः स्यात् यदि ण अपि च ठक् इति एतत् प्रत्ययद्वयम् अत्र विहितं, तर्हि अपि अत्र एको गोत्रे इत्यस्य प्रत्ययस्य उपस्थित्या णकारस्य ठकः च निवृत्तिः भविष्यति। कुतः, गोत्रे एकः एव प्रत्ययः भवति इति नियमात्। तथा यदि स्यात् तर्हि अस्य सूत्रस्य आरम्भः अथवा अस्य एतेन सूत्रेण विधीयते यः णप्रत्ययः, यश्च ठक् प्रत्ययः, सः व्यर्थः खलु भविष्यति। अतः व्यर्थः सन् अत्र अयं णप्रत्ययः अथवा ठक् प्रत्ययः इदं ज्ञापयति यत् अत्र एतत् प्रत्ययद्वयस्य आरम्भसामर्थ्यादेव अयं प्रत्ययः युवापत्यार्थे भवति, न तु गोत्रापत्यार्थे भवति। अतः गोत्रापत्यार्थकप्रकृतिः अत्र स्वीक्रियते। गोत्रप्रत्ययान्ता या प्रकृतिः, तस्याः प्रकृतेः यः णप्रत्ययः यश्च ठक् प्रत्ययः, सः प्रत्ययः युवापत्यार्थे भवति इति
एवं रीत्या अस्य सूत्रस्य आरम्भसामर्थ्यात् अयं सिद्धान्तः अत्र ज्ञातः भवति। समीचीनम्। तर्हि अस्माभिः इदं ज्ञातं यत् एतेन सूत्रेण यः णप्रत्ययः यश्च ठक् प्रत्ययः विधीयमानः वर्तते सः युवापत्यार्थे विधीयमानः वर्तते। तर्हि आहत्य अस्य अर्थः कः निष्पन्नः भविष्यति इति चेत् गोत्रं या स्त्री अर्थात् गोत्रप्रत्ययान्तः यः शब्दः स्त्रीलिङ्गस्थः तद्वाचकात् णप्रत्ययः ठक् प्रत्ययश्च भवति युवापत्यार्थे कुत्सायां गम्यमानायाम् इति आहत्य अस्य सूत्रस्य अर्थः सम्पन्नः भवति इति। समीचीनं भवतु। ततः तत्र अग्रे उच्यते, उदाह्रियते, उदाहरणं प्रस्तूयते। गार्ग्याः अपत्यं गार्गः गार्गिको वा जाल्मः इति। जाल्मः तत्र कुत्सावाचकः शब्दः अथवा तत्र निन्दावाचकः शब्दः वर्तते। जाल्मः इति शब्दश्रवणेन यद्यपि समासेषु अपि अयं शब्दः खट्वा क्षेपे इति सूत्रोदाहरणसमये आगतः आसीत्, भवन्तः स्मरेयुः यदि। तत्र खट्वारूढः जाल्मः, खट्वारूढो जाल्मः इति उदाह्रियते स्म। जाल्मशब्दः निन्दावाचकः, क्षेपवाचकः भवति, निन्दा गम्यमाना भवति एतस्य शब्दस्य प्रयोगद्वारा। तर्हि तत्र मया स्मर्यते उर्दू शब्दः एकः स्मर्यते। उर्दूभाषायां जालिम् इति एकः शब्दः उच्यते। तत्र जालिम्, जालिमपि निन्दावाचकः शब्दः एव भवति। यः क्रूरः हिंसकः दुष्टः भवति तस्य कृते जालिम् इति वदन्ति। तत्र वस्तुतः उर्दू उच्चारणे जालिम् इति कथयन्ति। तर्हि सः अपि शब्दः इतः एव जाल्मशब्दादेव निर्गतः स्यात् इति अनुमीयते। बहवः शब्दाः उर्दू मध्ये सन्ति, ये शब्दाः संस्कृतशब्दाः वर्तन्ते। यथा नाम इति शब्दः अस्ति, शुद्धरीत्या उर्दू मध्ये, फार्सी मध्ये, अरबी मध्ये सर्वत्र नाम इत्येव व्यवह्रियते। अस्तु, तत्तद्भाषायां शब्दस्य अर्थसाम्यपूर्वकं कश्चन विचारः अत्र प्रसङ्गवशादागतः, यद्यपि सः विषयः अत्रत्यः न अस्माकिनः। भवतु। तर्हि उदाहर्तव्यं वर्तते। उदाहरणद्वयम्। अणप्रत्ययपक्षे उदाहरणं साधनीयं वर्तते। गार्गः अपि च ठक् प्रत्ययपक्षे उदाहरणं साधनीयं वर्तते गार्गिकः इति। विग्रहस्तु कथं भविष्यति? गार्ग्याः अपत्यं गार्गः। गार्गी इति च रूपं यद् भवति तत् गर्गस्य गोत्रापत्यं स्त्री भवति। सम्यक्। तच्च अस्माभिः स्त्रीप्रत्ययप्रकरणे अपि साधितं वर्तते। अधुना पुनरपि प्रक्रियां कथयन् तत्र एषः व्याख्याता अग्रे सरति। किं कथयति पश्यन्तु। गर्गस्य गोत्रापत्यं स्त्री गार्गी। कथं? स्मरन्तु, तत्र स्त्रीप्रत्ययप्रकरणे या प्रक्रिया पठिता आसीत्, अथवा अत्रैव गर्गादिभ्यो ञञ इत्यादि सूत्रपठनसमये या प्रक्रिया पठिता आसीत् तां स्मरन्ति चेत् अत्रत्यः विषयः अपि भवद्भिः ज्ञातः भवति, अथवा अत्रत्यं विषयं पठित्वा तत्रत्यः विषयः स्मृतः भविष्यति। कथयति गर्गादिभ्यः इति यङ्, गर्गादिभ्यो यङ् इत्यनेन सूत्रेण गर्गस्य गोत्रापत्यं स्त्री इत्यस्मिन् अर्थे यङ् इति प्रत्ययः भवति इत्यर्थः।
का स्थितिर्जायते? गर्ग य आदिवृद्धिः गार्ग य तत्र गार्ग इत्यत्र विद्यमानः अन्त्यः यः अकारः तस्य लोपः गार्ग य गार्ग्य समीचीनं। कथयति अग्रे ञयश्च इति ङीप् ञयश्च इत्यनेन सूत्रेण ङीप् इति प्रत्ययः भवति। अतः गार्ग्य ई समीचीनम्। अग्रे कथयति यस्य इत्यकारलोपः पुनः गार्ग्य इत्यत्र यः विद्यमानः अकारः तस्यापि लोपः भवति। का स्थितिः जायते? गार्ग्य ई इत्यवस्थायां हलस्तद्धितस्य इति यकारलोपः अनेन यकारस्यापि लोपः भवति। गार्ग ई गार्गी सुप्रत्ययः हल्यादिना सोर्लोपः गार्गी इति रूपम् अवशिष्टं भवति। समीचीनम्। ततः कथयति गार्ग्य इतः नाम गार्गी इति साधनानन्तरं मूले यद् उदाहरणमुक्तं तस्य चर्चा आरब्धा भवति। किमुक्तं मूले? गार्ग्याः अपत्यं गार्गः। तत्र पश्यन्तु अग्रे व्याख्याता कथयति गार्ग्याः अपत्यं युवा इति विग्रहः अग्रे भवति। कथयति कः गार्ग्याः अपत्यं युवा कुत्सायां गार्गः इति खलु साधनीयं। तर्हि तत्र कथयति पितुरविज्ञाने मात्रा व्यपदेशः कुत्सनम् इति। नाम पितुः अविज्ञाने सति मात्रा यः व्यपदेशः क्रियते यः व्यपदेशः भवति सः व्यपदेशः कुत्सनम् इत्युच्यते। व्यपदेशः इत्यस्य शब्दस्य कपटः इत्यपि अर्थः कश्चन भवति। नाम पुत्रः यः वर्तते सः जाल्मत्वं भजते नाम कुत्सनत्वं भजते। कुतः? यदि मात्रा क्वचित् व्यपदेशः कृतः भवति अर्थात् कपटं किमपि कृतं भवति। कीदृशं कपटं? तर्हि कपटम् अत्र कीदृशमपि भवितुम् अर्हति। यथा कदाचित् व्यभिचारवशात् यः वस्तुतः भर्ता पतिः इत्यर्थः तस्य सकाशात् अस्य पुत्रस्य उत्पत्तिः न जाता स्यात्, परन्तु अपरेण सह सम्बन्धं विधाय अस्य पुत्रस्य उत्पत्तिः यदि जाता स्यात् तर्हि अयं पुत्रः जाल्मः भवति। नाम तत्र तस्य निन्दा भवति लोके। किं भोः अस्य पश्य माता तादृशी अस्ति, एवं कृतवती, एतादृशम् उत्पादितवती, अतः तत्र निन्दा गम्यमाना भवति। केवलम् इदम् एकमेव कारणं न, अन्यानि अपि कारणानि तत्र अन्यैः अपि कारणैः तत्र मात्रा व्यपदेशे सति कुत्सनत्वम् अथवा निन्दात्वं गन्तुं शक्नोति। भवतु। कथयति यद्यपि णप्रत्यये ठकः इकादेशे च तर्हि अस्तु, तर्हि गार्ग्य नाम गार्ग्याः अपत्यं गार्गः गार्गिकः इति खलु साधनीयम् अस्माभिः। तर्हि अत्र किं गार्गी इत्यस्मात् शब्दात् णप्रत्ययः अथवा ठक् प्रत्ययः भविष्यति वा, अथवा गार्ग्य इत्यस्मात् णप्रत्ययः अथवा ठक् प्रत्ययः भविष्यति वा इति अत्र चर्चा अस्ति कर्तव्या। तदर्थम् अग्रे कथयति किं यद्यपि णप्रत्यये ठकः इकादेशे च ण इत्यस्य द्वौ प्रत्ययौ खलु एतेन क्रियेते सूत्रेण। एकः ण इति प्रत्ययः, तस्य किम् अवशिष्यते? अ। द्वितीयः प्रत्ययः कः? ठक्, तस्य किम् अवशिष्यते? ठ। तस्य स्थाने कः आदेशः इति चेत् इकादेशः। एवं तर्हि इकादेशे सति
अपि च अणप्रत्ययस्य अ इति अवशेषे सति कथयति यस्येति च इति लोपे नाम यस्येति नाम गार्गी इत्यस्मात् अणप्रत्ययः कृतः। चिन्तयन्तु गार्गी अ, अण इत्यस्य कः अवशिष्टः अ, ईकारस्य लोपः गार्ग अ, एवं ठकः पक्षे चिन्तनं कुर्वन्तु। गार्गी ठक् गार्गी इक यस्येति च इत्यनेन ईकारस्य लोपः अतः प्रथमे पक्षे नाम अणप्रत्यये पक्षे गार्ग गार्ग ठकः पक्षे गार्ग इक गार्गिक इति रूपद्वयं सिद्ध्यति खलु। यस्येति कथयति तदेव कथयति यस्येति च इति लोपे गार्गः गार्गिकः इति सिद्ध्यति। नाम एतत् प्रयोगद्वयमपि अस्माकं सविधे उपलब्धं भवति सिद्ध्यति। अग्रे कथयति तथापि वस्तुस्थितिमाह तथापि तत्र वास्तविकीं स्थितिं कथयति। नाम वस्तुतः अत्र प्रक्रिया कथं प्राप्ता भवति तत् कथयति। तत्र पुंवद्भावादिति मूले पश्यन्तु भस्याढे तद्धिते इति पुंवद्भावात् गार्ग्यशब्दात् अणठकौ इति तत्र भस्याढे इति पुंवत्वे सति ङीपः निवृत्तौ नाम तत्र गार्ग्यशब्दात् खलु ङीप् इति कृतः न गार्गी इति शब्दः अस्ति खलु। तर्हि गार्गी इत्यत्र भस्य अढे तद्धिते इति खलु उच्यते। तर्हि गार्गी इत्यत्र मूलशब्दः कः आसीत् गार्ग्य तस्मात् कः प्रत्ययः कृतः ङीप् इति प्रत्ययः कृतः समीचीनं। तर्हि गार्ग्याः अपत्यम् इति खलु विग्रहः कृतः। तर्हि गार्ग्याः अपत्यम् इत्यवस्थायां कः प्रत्ययः आगच्छति नाम कः सुप् प्रत्ययः आगच्छति ङस् इति सुप् प्रत्ययः आगच्छति। तस्य किम् अवशिष्यते अस् इति अवशिष्यते। तर्हि तत्र उच्यते भस्य अढे तद्धिते एवं खलु पुंवद्भावात् गार्ग्यशब्दात् णठकौ इति। नाम अणप्रत्यये परतः अपि च नाम अणप्रत्ययः ढक् प्रत्ययः च यः वर्तते सः प्रत्ययः अपि च सः ढक् प्रत्ययः ठक् इति प्रत्ययः ढ भिन्नः वर्तते। वार्तिकं पूर्वं पठितमस्ति अस्माभिः भवन्तः स्मरन्ति यदि भस्य अढे तद्धिते इति नाम ढ भिन्ने तद्धिते प्रत्यये परतः भसंज्ञकः यः शब्दः भवति तस्य पुंवद्भावः भवति इति वार्तिकं बहुव्रीहिप्रकरणे पुंवद्भावप्रपञ्चसमये अस्माभिः स्फुटीकृतम्। एवञ्च अणप्रत्ययः यः वर्तते सः ढ भिन्नः वर्तते। ठक् प्रत्ययः सोऽपि ढ भिन्नः वर्तते। अतः ततः तस्मिन् परतः अथवा तस्मिन् प्रत्यये कर्तव्ये गार्गीशब्दस्य तत्र पुंवद्भावः भवति। अतः पुंवद्भावे सति तत्र ङीपः निवृत्तिः भवति। तदेव कथयति व्याख्याता पश्यन्तु भस्याढे तद्धिते पुंवत्वे सति ङीपो निवृत्तौ नाम ङीपः निवृत्तिः भवति भूतपूर्वगत्या नाम तस्य पूर्वं यः मूलशब्दः आसीत् गार्ग्य तस्य शब्दस्य एव तत्र ग्रहणं भवति भूतपूर्वगत्या स्त्रीवाचकत्वम् आदाय नाम पुंवद्भावे सति तस्य स्त्रीवाचकत्वम् आदाय गार्ग्यशब्दादेव अत्र अणप्रत्ययः ठक् प्रत्ययः च भवति इति। तत्र गार्गीति ज्ञन्तात् यद्यपि सिद्ध्यति सत्यम् अङ्गीकुर्मः परन्तु वस्तुतः प्रक्रियायाः क्रमः एषः भवति इति। तत्र विचारणीयः अंशः एषः अपि अस्ति यत् अणप्रत्यये परतः ठक् प्रत्यये परतः एव भसंज्ञां प्राप्स्यति गार्गी इति शब्दः। अतः अणप्रत्ययः आदौ ठक् प्रत्ययः वा आदौ अपेक्षितः ततः परमेव तस्य भसंज्ञा भविष्यति।
तर्हि प्रत्ययः एव यदि आदौ जातः तर्हि किं प्रयोजनं भसोञ्जया, किं प्रयोजनं च पुंवद्भावस्य, किं प्रयोजनं च पुंवद्भावात् कृतस्य णस्य ढस्य च, यतः णस्य ठकः च, यतः णठकौ तु पूर्वमेव अपेक्षितौ। अतः तत्र उच्यते किं भूतपूर्वगत्या इति। नाम ण अपि च ठक् इत्यनयोः प्रवृत्तेः अपि पूर्वं यः गार्गीशब्दः भवति सः शब्दः भूतपूर्वां गतिम् आश्रित्य एव प्रत्ययौ आश्रित्य एव भत्वं समवाप्य पुंवद्भावं प्राप्नोति। तर्हि तत्र इतोपि प्रश्नः भवतां बुद्धौ स्यात्, भोः साक्षात् सिद्ध्यति खलु, कापेक्षा एवं रीत्या पुंवद्भावानन्तरं गार्ग्यशब्दात् ठकः इकस् णस्य च विधानेन इति चेत् प्रक्रियायाः वस्तुतः क्रमः सः वर्तते, तस्य अत्र प्रयोजनं न ज्ञायेत। पुंवद्भावप्रकरणादिषु तु प्रयोजनम् अस्माभिः दृष्टमेव। अत्र प्रसङ्गवशात् तस्य प्राप्तिः अस्ति, अतः वस्तुतः प्रक्रिया अस्माभिः एवमेव निर्वाह्या इति तत्र उच्यते। मित्राणि, अद्यतनपाठे तावत् एतावानेव विशेषः अस्माभिः पठ्यते। श्वस्तनपाठे वयं पुनस्तत्र उपस्थिताः भविष्यामः। अग्रिमे पाठे अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्यास्य 35 एषः पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।